जय श्री कृष्ण दिस वीडियो इज फॉर गीता ओलिंपियाड ट्वेंटी ट्वेंटी फाइव परमात्मने श्री श्रीमद् नम श्रीमद्भगवदीता अथ द्वादोध्याय अर्जुन उवाच एवं सततयुक्ता ये भक्ता पर्युपासते ये चाप्यक्षरमव्यक्तन्ते तेषां के योगवित्तमाः श्रीभगवानुवाच मय्यावेश्यमनो ये मा नित्ययुक्ता उपासते श्रद्धया परयोपेतास्ते मे युक्ततमामताः येतोक्षरमनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्य कूटस्तमचलं ध्रुवं सन्त्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः क्लेशोऽधिकतरस्तेषामव्यक्ता सक्तचेतसाम् अव्यक्ता, अव्यक्ता हि गतिर्दुःखं देहवद्भिरवाप्यते ये तु सर्वाणि यि सन्यस्य मत्पराः अनन्येनैव योगेन मान्ध्यायन्त उपासते तेषामहं समुद्धत्ता भवामि न चिरात् पार्थ मय्यावेशित चेतसां मय्येव मन आधत्स्व मयि बुद्धिं निवेशया निवसिष्यसि मय्येव अथ ऊर्ध्वं संशयः अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् योगेन ततो मामिच्छाप्तुं धनञ्जय अभ्यासेऽपि समर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि अथैतदप्यशक्तोऽसि कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्यागन्तदः कुर्यथात्मवान् श्रेयो हि ज्ञानमभ्यासा ज्ञाना विशिष्यते ध्यानात् कर्मफलत्यागस्त्यागाच्छान्दिरनन्तरम् अद्वेष्टा सर्वभूतानां मैत्रः करि नर्ममो निरहंकार सम दुख क्षमे सन्तुष्टस्सतयोगी यथात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिर्यो मद्भक्तः स मे प्रियः यस्मान्नो द्विजते लोको लो लोकान्नो द्विजते चयः हर्षामर्षभयोद्वेगैर्मुक्तो यः स च मे प्रियः अनपेक्षश्चुजिर्दक्षम् उदासीनो गतव्यथः सर्वारम्भपरित्यागी यो मद्भक्तः स मे प्रियः यो नहृष्यति नएषि न ना शोचति नाक्षति शुभाशुभपरिगी भक्तिमा सें प्रिय सामशत्रोच मित्रे चथापन शीतोषसुखदुखेशु सम संग विवर्जिता तुय्यंतास्तुतिर्मौनी संतुष्टो ये कैनचिदिकेतस्थिमतीर्भक्तिमा प्रियो नरः ये तु धर्म्यामृतमित यथोक्तम् पर्युपासते श्रद्धाना मत्परमा भक्तास्तेतीव मे प्रियाः ॐ तत्सदि श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम द्वादशोऽध्यायः ॐ श्रीकृष्णार्पणमस्तु 帰りよーん。